श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 19विंशत्युत्तरशततमः सर्गः। सीतायाः अग्निप्रवेशः। एवमुक्ता तु वैदेही परुषं रोमहर्षणं राघवेण सरोषेण भृशं प्रव्यथिताभवत्। सा तदश्रुतपूर्वं हि जने महति मैथिली श्रुत्वा भर्तृवचोरूक्षं लज्जया व्रीळिताभवत्। प्रविशन्तीव गात्राणि स्वान्येव जनकात्मजा वाक्शल्यैस्तैः सशल्येव भृशम् अश्रूण्यवर्तयत्। ततो बाष्पपरिक्लिष्टम् प्रमार्जन्ते स्वमाननम् शनैर्गद्गदया वाचा भर्तारम् इदमब्रवीत्। किं माम् असदृशं वाक्यम् ईदृशं श्रोत्रदारुणं रूक्षं श्रावयसे वीर प्राकृतः प्राकृतामिव। न तथास्मि महाबाहो यथा त्वम् अवगच्छसि प्रत्ययं गच्छ मे येन चारित्रेणैव ते शपे। पृथक् स्त्रीणां प्रचारेण जातिं तां परिशङ्कसे परित्यजे मां शङ्कां तु यदि तेऽहं परीक्षिता। यद्यहं गात्रसंस्पर्शं गतास्मि विवशा प्रभो कामकारो न मे तत्र दैवं तत्रापराध्यति। मदधीनं तु यत्तन्मे हृदयं त्वयि वर्तते पराधीनेषु गात्रेषु किं करिष्याम्यनीश्वरा। सह संवृद्धभावाच्च संसर्गेण च मानदा यद्यहं तेन विज्ञाता हता तेनास्मि शाश्वतम्। प्रेषितस्ते यदा वीरः हनुमान् अवलोककः लङ्कास्थाहं त्वया वीर किं तदा न विसर्जिता। प्रत्यक्षं वानरेन्द्रस्य तद्वाक्यसमनन्तरं त्वया सन्त्यक्तया वीर त्यक्तं स्याज्जीवितं मया। न वृथा ते श्रमोऽयं स्यात् संशयेऽन्यस्य जीवितं सुहृज्जनपरिक्लेशः न चायं निष्फलस्तव। त्वया तु नरशार्दूल क्रोधमेवानुवर्तता लघुनेव मनुष्येण स्त्रीत्वमेव पुरस्कृतम्। अपदेशेन जनकात् नोत्पत्तिर्वसुधातलात् मम वृत्तं च वृत्तज्ञा बहुतेन पुरस्कृतम्। न प्रमाणीकृतः पाणिः बाल्ये बालेन पीडितः
मम भक्तिश्च शीलञ्च सर्वं ते पृष्ठतः कृतम् एवं ब्रुवाणा रुदती बाष्पगद्गदभाषिणी अब्रवील्लक्ष्मणं सीता दीनं ध्यानपरं स्थितम् चितां मे कुरु सौमित्रे व्यसनस्यास्य भेषजम् मिथ्योपघातोपहता नाहं जीवितुमुत्सहे अप्रीतस्य गुणैर्भर्तुः त्यक्ताया जनसंसदि या क्षमा मे गतिर्गन्तुं प्रवेक्ष्ये हव्यवाहनम् एवमुक्तस्तु वैदेह्या लक्ष्मणः परवीरः अमर्षवशमापन्नः राघवाननमैक्षत स विज्ञाय ततश्छन्दम् रामस्याकारसूचितम् चितां चकार सौमित्रिः मते रामस्य वीर्यवान् अधोमुखं तदा रामं शनैः कृत्वा प्रदक्षिणम् उपासर्पत वैदेही दीप्यमानं हुताशनम् प्रणम्य देवताभ्यश्च ब्राह्मणेभ्यश्च मैथिली बद्धाञ्जलिपुटा चेदम् उवाचाग्निसमीपतः यथा मे हृदयं नित्यं नापसर्पति राघवात् तथा लोकस्य साक्षी मां सर्वतः पातु पावकः यथा मां शुद्धचारित्रां दुष्टां जानाति राघवः यथा लोकस्य साक्षी मां सर्वतः पातु पावकः कर्मणा मनसा वाचा यथा नातिचराम्यहं राघवं सर्वधर्मज्ञं तथा मां पातु पावकः आदित्यो भगवान् वायुः दिशश्चन्द्रस्तथैव च अहश्चापि तथा सन्ध्ये रात्रिश्च पृथिवी तथा यथान्येऽपि विजानन्ति तथा चारित्रसंयुताम् एवम् उक्त्वा तु वैदेही परिक्रम्य हुताशनम् विवेशज्वलनं दीप्तं निस्सङ्गेनान्तरात्मना जनः स सुमहांस्त्रस्तः बालवृद्धसमाकुलः ददर्श मैथिलीं तत्र प्रविशन्तीं हुताशनम् सा तप्तनवहेमाभा तप्तकाञ्चनभूषणा पपातज्वलनं दीप्तं सर्वलोकस्य सन्निधौ ददृशुस्तां महाभागां प्रविशन्तीं हुताशनं सीतां कृष्णास्त्रयो लोकाः पुण्याम् आज्याहुतिमिव प्रचुक्रुषुः स्त्रियः सर्वाः तां दृष्ट्वा हव्यवाहने पतन्तीं संस्कृतां मन्त्रैः वसोर्धारामिवाध्वरे ददृशुः तां त्रयो लोकाः
देवगन्धर्वदानवाः शप्तां पतन्तीं निरये त्रिदिवाद्देवतामिव तस्याम् अग्निं विशं त्यान्तो हाहेति विपुलः स्वनः रक्षसां वानराणां च सम्बभूवाद्भुतोपमः इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 19विंशत्युत्तरशततमः सर्गः।